ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ. ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಗುರುರಾಯರ ಮಹಾನ್ ಭಕ್ತರು. ರಾಯರು ಭೂಮಿಯಲ್ಲಿ ಇದ್ದಾಗಲೇ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಅವರ ಜೊತೆ ಇದ್ದರು. ಅಂತಹ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಬರೆದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಗುರುರಾಯರ ಮಂತ್ರವನ್ನು ಗುರುವಾರದ ಈ ದಿನ ನಾವು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪ್ರತಿದಿನ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಜೀವನ ಪೂರ್ತಿ ಸುಖ ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ. ಹೀಗೆಂದು ಈ ಮಂತ್ರದಲ್ಲೇ ಹೇಳಲಾಗಿದೆ. ಈ ಮಂತ್ರವನ್ನು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ. ಕಾರಣಾಂತರಗಳಿಂದ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಮಂತ್ರವನ್ನು ಶ್ರವಣ ಮಾಡಿ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಈ ಮನೆಮದ್ದು ಮೂತ್ರಪಿಂಡಗಳ ಆರೋಗ್ಯವನ್ನು ಕಾಪಾಡುತ್ತದೆ. ಸಿಹಿಗುಂಬಳಕಾಯಿಯ ಬೀಜವನ್ನು ಬಳಸುವುದರಿಂದ ಮೂತ್ರಪಿಂಡಗಳು, ಅಂದರೆ ಕಿಡ್ನಿಗಳು ಆರೋಗ್ಯವಂತವಾಗಿರುತ್ತವೆ. ಸಿಹಿ ಕುಂಬಳಕಾಯಿಯ ಬೀಜವನ್ನು ಚೆನ್ನಾಗಿ ತೊಳೆದು ಅದನ್ನು ಬಿಸಿಲಿನಲ್ಲಿ ಒಣಗಿಸಿ. ಒಣಗಿಸಿದ ನಂತರ ಬೀಜಗಳನ್ನು ಕುಟ್ಟಿ ಪುಡಿ ಮಾಡಿ ಅಥವಾ ಮಿಕ್ಸಿಯಲ್ಲಿ ಹಾಕಿ ಗ್ರೈಂಡ್ ಮಾಡಿ. ಇಷ್ಟು ಮಾಡಿದ ನಂತರ ಸಿಹಿ ಕುಂಬಳಕಾಯಿಯ ಬೀಜದ ಪುಡಿಯ 1 ಚಮಚವನ್ನು ನೀರಿಗೆ ಹಾಕಿ ವಾರಕ್ಕೆ ಒಂದು ಬಾರಿ ಕುಡಿಯಿರಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಜೈ ಗುರುದೇವ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः। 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 सम्प्राप्य मोदते नित्यं। नित्यं गुरुवर्यप्रसादतः। सम्प्राप्य मोदते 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 नित्यं गुरुवर्य प्रसादतः। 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 सम्प्राप्य मोदते नित्यं। नित्यं गुरुवर्यप्रसादतः। सम्प्राप्य मोदते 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 नित्यं गुरुवर्यप्रसादतः।